श्री श्रीनवदुर्गास्तोत्रम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं पठित्वा पाठयित्वा च नरोमुच्येत्सङ्कटात् अज्ञात्वा कवचं देवी दुर्गामन्त्रं च योजपे न चाप्नोति फलं तस्य परं च नरकं व्रजेत् शिरः पातु ललाटे शूलधारिणी चक्षुषी खेचरी पातु कर्णौ चत्वरवाशिनी सुगन्धानाशिकं पातु वदनं शर्वधारिणीम् जिह्वां चण्डिका देवी ग्रीवां शोभद्रिका तथा अशोकवाशनी चेतो द्वौ बाहू वज्रधारिणी हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी द्वावूरुविन्ध्यवासिनी महाबला च जङ्घे द्वौ पादो भूतलवाचरे एवं स्थितासि देवि त्वं त्रैलोके रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोऽस्तु ते शृणु देवी प्रवक्षामि कवचं सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरोमुच्य सङ्कटात् अज्ञात्वा कवचं देवी दुर्गामन्त्रं च यो जपे न चाप्नोति फलं तस्य परं च नरकं व्रजेत् उमादेवी शिरः पातु ललाटे शूलधारिणी चक्षुषी खेचरी पातु कर्णौ चत्वर्वासिनी सुगन्धानाशिकं पातु वदनं सर्वधारिणीं जिह्वां च चण्डिका देवी ग्रीवां शोभद्रिका तथा अशोकवासिनी चेतो द्वौ बाहू वज्रधारिणी ललिता ललितादेवी उदरं सिंहवाहिनी कटिं भगवती देवी द्वावूरुविन्ध्यवासिनी महाबला च जङ्घे द्वौ पादो भूतलवासिनी एवं स्थितासि देवी त्रैलोके रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोऽस्तु ते शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं पठित्वा पाठयित्वा च नरोमुच्यसङ्कटात् अज्ञात्वा कवचं देवी दुर्गामन्त्रं च योजपे न चाप्नोति फलं तस्य परं च नरकं व्रजेत् शिरः पातु ललाटे शूलधारिणी चक्षुषी खेचरी पातु कर्णौ चत्वरवाशिनी सुगन्धानाशिकं पातु वदनं सर्वधारिणीम् जिह्वां चण्डिका देवी ग्रीवां शोभद्रिका तथा अशोकवाशनी चेतो द्वौ बाहू वज्रधारिणी हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी द्वावूरुविन्ध्यवासिनी महाबला च जङ्घे द्वौ पादो भूतलवासिनी एवं स्थितासि देवी त्वं रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोऽस्तु ते इति नवदुर्गास्तोत्रं सम्पूर्णम्